शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्त भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच। श्रुत्वा धर्मान् पावनानि च सर्वश युधिष्ठिर शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कर्म चन्तः प्राप्नुयार्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपं मुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्च्य नित्यं भक्त्या पुरुषं व्ययं ध्यायनस्तुवन् नमस्यन्तस्य यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्जय नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् देवतं देवतानां च भूतानां योऽव्यपिता। एतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगाक्षे। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वर नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुर्भूतादिनिधिर्व्ययः सम्भवो भावनो भर्ता प्रभुवः प्रभुरीश्वर स्वयंभू शम्भुरादित्य पुष्कराक्षो माश्वतः स्वनः। अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मर प्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरो ध्रुवः आग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः। प्रभूतस्त्रीकुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रम क्रम अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान्। सुरेश शरणं शरम विश्वरेता प्रजा भव असत्सरो व्यालः प्रत्यय सर्वदर्शन अज सर्वेश्वरः सिद्ध सिद्धि सर्वादिच्युत वृषा कपिर्मेयात्मा सर्वयोग विनिश्रितः वसुर्वसुमना सत्यः समात्मा संनित्ये समः अमोघ पुण्डरीकाख्यो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः अमृतः शाश्वतः शाश्वतः स्थाणुर्वरारोहो महातपा सर्वगः सर्वविद्वानिर्विश्वसेनो जनार्दन वेदो वेदवेद्व्याङ्गो वेदाङ्गो वेदवित् कवि लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टश्चतुर्भुज भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिज अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रासुर्मोघ शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोषासो महाबल महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृतिः अनिर्देश्य वपु श्रीमान् मेयात्मा महादृदृक् महेश्वासो मयिर्भर्ता श्रीनिवास सतां गति अनिरुद्धसुरानन्दो गोविन्दो गोविन्दां पतिः मर्चिर्मर्दनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सूतपा पद्मनाभ प्रजापति अमृत्यु सर्वदृक् सिंह सन्धाता सन्धिमान् स्थिर अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्य सत्यपराक्रम निमिषो निमिष संवी वाचस्पतिरुदारथी अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्य संप्रमर्दनः अहं संवर्तको बहिर्निलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभू सत्कर्ता सत्कृतः साधुजना नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकी शुचि सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदर वर्धनो वर्धमानस्य विविक्तस्तुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूप शिपिविष्टप्रकाशन ओजस्तेजोद्धितिधरः प्रकाशात्मा प्रतापन ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रासुर्भास्करद्युति अमृतासुद्भवो भानु शशबिन्दो सुरेश्वर औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यपवन्नाथ पवन पावनो नलः कामः काम कृत्कान्तः काम काम प्रदः प्रभु युगादित्योगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रजीदनञ्जितः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नौसो वृतः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधर। अच्युत प्रथित प्राण प्राणदो वासवानुजः अपां निधिरिधिष्ठानं प्रमत्त प्रतिष्ठितः स्कंद स्कंधरो धुर्यो वरदो वायुवाहन वासुदेवो बृहद्भादुनुरादिदेव पुरंदरः अशोकस्तारणस्तारसूरसौर्जनेश्वरः अनुकूल सदावर्त पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीर्वृत महर्षि सिद्ध्यो विद्यात्मा माख्यो गरुडध्वजः अतुल सर्वो भीम समयज्ञो हविर्हरि सर्वलक्षणलक्षणयो लक्ष्मीवान् समितिञ्जयः विच्छरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासन उद्भव शोभणो देव श्रीगर्भ परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थान संस्थान स्थान दो ध्रुव परर्धि परम स्पष्ट स्तुष्ट पुष्ट शुभेक्षण रामो विरामो विरजो मार्गो नेवो नयो नयः वीर शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथु हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरुधो सज ऋतु सुदर्शन काल परमेष्टि परिग्रह उग्र सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजं व्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधन अनिर्विष्ण स्थविष्ठोर्धुर्मयूपो महामख नक्षत्रनेमी नक्षत्री क्षम क्षाम समीहन यज्ञ इज्यो मय यज्ञ क्रतु सत्रं सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रत सुमुख सूक्ष्म सुघोष सुगद सुहित मनोहरो जित्क्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैकर्म कृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्म गुप धर्म के धर्मे सदसच्छरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्ते निमि स्वस्थ सिंहो भूतमहेश्वर आदिदेवो महादेवो देवो सोदेव भृद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातन शरीरभूत भृद्भोक्ता कपीन्द्रो भूरि दक्षिण सोमपो मृतपः सोम पुरुत्ति जित्त पुरुषोत्तम विनियोजय सत्यसन्धो दासारसा त्वदाम्पति जियो विनयिता साक्षी मुकुन्दो मित विक्रम अम्भो निधिरन्तात्मा महो दधिशयोऽन्तकः अजो महार्ह स्वभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षिर्कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्यक्षो महाद्रिशृङ्गकृतान् कृतः महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदा स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तम सुधन्वा खण्डपरसुदारुणो द्रविणप्रदः दिवि स्पर्शद्। दिग्व्यासो वाचस्पतिर्योनिजः। त्रिसामा सामगः साम निर्वाणं भेषजं वृषक। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गं शान्तिदः स्वष्टा मुकुदकुवलेशयः। गोहितो गोपितिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ति निवृत्तात्मा संचेतात्मा क्षेमकृच्छवः। श्रीवत्स्वच्छा श्रीवासः श्रीपति श्रीमताम्बरः। श्रीदः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः। श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रय। स्वच्छ स्वङ्ग सतानन्दो नन्दिर्ज्योतिगणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः। उदीर्ण सर्वतः चक्षुरनीश शाश्वतः स्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विदो विशोधनः। अनिरुद्धो रतिप्रथ प्रद्युम्नो मितविक्रमः। कालनेमि निहावीर शौरी सूर्यजनेश्वरः। त्रिलोकात्मा त्रिलोकेश केशव केशिहाहरि। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्राह्मणयो ब्राह्मकृद्ब्राह्मा ब्रह्म ब्रह्मविवर्धन। ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्राह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतु महार्यज्वा महायज्ञो महाहवि। स्तव्य स्तौप्रिय स्तोत्रं स्तुति स्तोतारणप्रिय। पूर्णपूरयिता पुण्य पुण्यकीर्तिर्नामय। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वसुदेवो वसुर्वसुमनाहवि। सद्गति सत्कृति सत्ता सद्भूति सत्परायणः। सूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनु। भूतावासो वासुदेव सर्वासु निर्लयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरव्यक्त सद्मूर्ति सताननः। एकोनैक स्वकिं यतत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। वीरः विस्मयशून्यो धृताशीरचलचल। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्य सत्यमेधाधराधरः। तेजो वृषो दुतिधर सर्वशस्त्रविद्यम्बिताम्बरः। तग्रो निग्रहो व्यग्रो नैकसिंहो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूश्चतुर्गति। चतुरात्मा चतुर्भाव चतुर्वेद विदेक्पात्। समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रम। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्ग सुतस्तुवन्तिर्वर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभ सुलोचनः। अर्को वाजसन शृङ्गी यजन्तः सर्वविद्यै। सुवर्णबिन्दुरक्षोभ्य सर्वभागेश्वरेश्वरः। महारदो महागर्तो महाभूतो महानिधि। कुमुदः कुन्दरः कुन्दः पर्जन्य पावनो नीलः। अमृतासोऽमृत वपुः सर्वज्ञ सर्वतोमुखः। सुलभ सुव्रत सिद्ध शत्रुजे शत्रुतापनः। न्यग्रोधो दुम्बरो स्वस्थ चाणूरान्ध्रनिषूदनः। सहस्रार्चि सप्तजीव सप्तैधा सप्तवाहन। अमूर्तिर्निधनो चिन्त्यो भयक्रीदयनाशनः। अणुर्वृत्ककृषे स्थूलो गुणैर्भिन्नैर्गुणो महान्। अधृतः स्वधृतः स्वास्थ्य प्राङ्वासो वंशवर्धनः। भारवीत् कथितो योगी योगी स सर्वकामद। आश्रम श्रमण श्याम सुपर्णो वायुवाहन। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वशयो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायण। अभिप्राय प्रियाहोर्ह प्रियकृतिवर्धनः। विहाय सगतिर्ज्योतिषुरुचिर्हुत भूवभू। रविर्विरोचन सूर्य सविता रविलोचनः। अनन्तो हुद्भो भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विष्ण सदामर्षि लोकाधिष्ठानमुद्भुत। सनातनतम कपिल कपिरप्यय। स्वस्तिदः स्वस्तिकृ स्वस्ति स्वस्ति भू स्वस्ति दक्षिणः। औरन्द्रः कुण्डली चक्री विक्रमर्योजितशासनः। शब्दातिगः शब्दसः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः। वीतमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतया पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनपर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्योर्भयापः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भूयो लक्ष्मी सुवीरो रुचिराङ्गदः। जन्नो जन्मादिर्वीर्मो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासप्रजागरः। ऊर्ध्वगः तथाचार प्राणद प्रणवपर। प्रमाणं प्राणनिलय प्राणदेविद्या प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः। पूर्वशास्त्रोत्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा। यति तरत्यासु पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वित वासुदेवाश्रयो मर्त्यो वासुदेव परायणः। सर्वपापविशुद्धात्मा याति धाम सनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित्। जन्म मृत्युर्जरा व्याधिर्भयं नयोपजायते इमं स्तवं विज्ञान श्रद्धाभक्तिसमन्वित उच्चेतात्मकुच्छान्ति भक्तानां पुरुषोत्तमे चन्द्रार्जुनचक्राकं वासुदेवस्य वीर्येण विधृतात्मनः ससुरासुरगन्धर्वं दैत्योरजराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोर्बुद्धि सत्त्वं तेजो बलं धृति वासुदेवात्मकान्याहुक्षेत्रं क्षेत्रज्ञ एव च सर्वागमानाचारपरिकल्पते। आचार प्रभो धर्मो धर्मस्य प्रभुरच्युत ऋषयः देवा महाभूतानि धातवः जङ्गमाजन्मं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याभूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्वं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्यः इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुवाप्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। ॐ तत्सदिति श्री महाभारते षट्सहस्रस्या संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्म युधिष्ठिर संवादे श्री विष्णुर्दिव्य सहस्रनाम स्तोत्रम्। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्। इस प्रकार भगवान विष्णु के सहस्त्र नाम पूर्ण हुए। ये अतुलित फल देने वाला है, इसमें कोई संशय नहीं है। बोलिए सियापति रामचंद्र की जय, उमापति महादेव की जय, श्री बांके बिहारी लाल की जय, राधा रानी सरकार की जय, जय जय श्री राधे।